श्रीमते रामानुजाय नमः। श्रीभगवानुवाच। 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 अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः। अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः। अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः। दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम्। अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम्। अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम्। दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्। दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्। दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्। तेजः क्षमा धृतिः शौचं मद्रोहो नातिमानिता। तेजः क्षमा धृतिः शौचं मद्रोहो नातिमानिता। तेजः क्षमा धृतिः शौचं मद्रोहो नातिमानिता। भवन्ति सम्पदं दैवीमभिजातस्य भारत। भवन्ति सम्पदं दैवीमभिजातस्य भारत। भवन्ति सम्पदं दैवीमभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च। अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्। अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्। अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता। मा शुचः सम्पदं दैवीमभिजातोऽसि पाण्डव। मा शुचः सम्पदं दैवीमभिजातोऽसि पाण्डव। मा शुचः सम्पदं दैवीमभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारः न सत्यं तेषु विद्यते। न शौचं नापि चाचारः न सत्यं तेषु विद्यते। न शौचं नापि चाचारः न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम्। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम्। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम्। अपरस्परसम्भूतं किमन्यत्कामहैतुकम्। अपरस्परसम्भूतं किमन्यत्कामहैतुकम्। अपरस्परसम्भूतं किमन्यत्कामहैतुकम्। एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः। एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः। एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः। प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः। काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः। काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः। मोहाद् गृहीत्वान् सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः। चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः। चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः। कामोपभोगपरमा एतावदिति निश्चिताः। कामोपभोगपरमा एतावदिति निश्चिताः। कामोपभोगपरमा एतावदिति निश्चिताः। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। असौ मया हतः शत्रुः हनिष्ये चापरानपि। असौ मया हतः शत्रुः हनिष्ये चापरानपि। असौ मया हतः शत्रुः हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया। आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया। आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। अनेकचित्तविभ्रान्ताः मोहजालसमावृताः। अनेकचित्तविभ्रान्ताः मोहजालसमावृताः। अनेकचित्तविभ्रान्ताः मोहजालसमावृताः। प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। आत्मसम्भाविता स्तब्धा धनमानमदान्विताः। आत्मसम्भाविता स्तब्धा धनमानमदान्विताः। आत्मसम्भाविता स्तब्धा धनमानमदान्विताः। यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्। यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्। यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्। अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः। अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः। अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः। मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। तानहं द्विषतः क्रूरान् संसारेषु नराधमान्। तानहं द्विषतः क्रूरान् संसारेषु नराधमान्। तानहं द्विषतः क्रूरान् संसारेषु नराधमान्। क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु। क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु। क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु। आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि। आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि। आसुरीं योनिमापन्ना। जन्मनि जन्मनि। मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः। त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः। त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः। कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत्। कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत्। कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत्। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। यश्शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। यश्शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। यश्शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ। तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ। तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ। ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம்.